अथ द्वादशोऽध्यायः। रहुगण उवाच। नमो नमः कारणविग्रहाय स्वरूपतुच्छीकृतविग्रहाय नमो वधूतद्विजबन्धुलिङ्गनिगूढनित्यानुभवाय तुभ्यं। ज्वरामयार्तस्य यथागदं सन्निदाघदग्धस्य यथा हिमाम्बः कुदेहमाना हि विदष्टदृष्टेर्ब्रह्मन् वचस्ते मृतमौषधं मे। तस्माद्भवन्तं मम संशयार्थं प्रक्ष्यामि पश्चादधुना सुबोधम्। अध्यात्मयोगग्रथितं तवोक्तमाख्याहि कौतूहलचेतसो मे। यदाह योगेश्वर दृश्यमानं क्रियाफलं सद्व्यवहारमूलम् न ह्यञ्जसा तत्त्वविमर्शनाय भवानमुष्मिन् भ्रमते मनो मे। ब्राह्मण उवाच। अयं जनो नाम चलन् पृथिव्यां यः पार्थिवः पार्थिव कस्य हेतोः तस्यापि चाङ्घ्र्योरधिगुल्फजङ्घा जानूरुमध्योरशिरोधरांसाः अंसेऽधिदार्वी शिबिका च यस्यां सौवीरराजेत्यपदेश आस्ते यस्मिन् भवान् रूढनिजाभिमानो राजास्मि सिन्धुष्विति दुर्मदान्धः शोच्यानिमांस्त्वमधिकष्टदीनान् विष्ट्या निगृह्णन् निरनुग्रहोऽसि जनस्य गोप्तास्मि विकथमानो न शोभसे वृद्धसभासु धृष्टः यदाक्षितावेव चराचरस्य विदामनिष्ठां प्रभवं च नित्यं तन्नामतोऽन्यद्व्यवहारमूलं निरूप्यतां सत्क्रिययानुमेयम्। एवं निरुक्तं क्षितिशब्दवृत्तमसन्निधानात् परमाणवो ये अविद्यया मनसा कल्पितास्ते येषां समूहेन कृतो विशेषः। एवं कृशं स्थूलमणुर्बृहद्यत् असच्च सज्जीवमजीवमन्यत् द्रव्यस्वभावाशयकालकर्म नाम्ना जयावेहि कृतं द्वितीयम्। ज्ञानं विशुद्धं परमार्थमेकमनन्तरं त्वबहिर्ब्रह्म सत्यम् प्रत्यक्प्रशान्तं भगवच्छब्दसंज्ञं यद्वासुदेवं कवयो वदन्ति। रहुगणैतत्तपसा न याति न चेज्यया निर्वपणाद् गृहाद्वा न छन्दसा नैव जलाग्निसूर्यैर्विना महत्पादरजोऽभिषेकम्। यत्रोत्तमश्लोकगुणानुवादः प्रस्तूयते ग्राम्यकथाविघातः निषेव्यमाणो नुदिनं मुमुक्षोर्मतिं सतिं यच्छति वासुदेवे। अहं पुरा भरतो नाम राजा विमुक्तदृष्टश्रुतसङ्गबन्धः आराधनं भगवत ईहमानो मृगो भवं मृगसङ्गाद्धतार्थः। सा मां स्मृतिर्मृगदेहेऽपि वीरकृष्णार्चनप्रभवानो जहाति अथो अहं जनसङ्गादसङ्गो विशङ्कमानो विवृतश्चरामि। तस्मान्नरो सङ्गसुसङ्गजातज्ञानासीनेहैव विवृक्णमोहः हरिं तदीहा कथनश्रुताभ्यां लब्धस्मृतिर्यात्यतिपारमध्वनः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ब्राह्मणरहुगणसंवादे द्वादशोऽध्यायः।